हिरण्यवर्णां हरिणीं सवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां मृतवत्यां हस्तनादप्रबोधिनीं श्रीं देवीमवह्वये श्रीर्मा देवी जुषदां कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रान् वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रीं चन्द्रां प्रभासां यशसाज्वलन्तीं श्रीं लोके देवजुष्णामधारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणश्च तां वृणे आदित्यवर्णे तपसोति जातो वनस्पतिस्तव वृक्षोद्बिल्वः तस्य फलान् तपसा नुदन्तु मायान्तरायाश्च वाक्या अलक्ष्मीः उभयतमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृत्यं ददातु मे क्षुप्तिपासामलान् ज्येष्ठाव लक्ष्मीर्नाशयाम्यहम् अभूतमसमृत्यं च सर्वान् निर्मतमे गृहात् गन्धद्वारां ईश्वरेकं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकोतिं वाचः सत्यमसीमहि पशूनां रूपमनस्य मे श्रीश्रेताञ्जसः